अथ चतुर्थोऽध्यायः। अथ चतुर्थोऽध्यायः। इन्द्रादिस्तुतिः। इन्द्रादिस्तुतिः। ध्यानम्। ध्यानम्। ॐ कालाब्राभाङ्कटाक्षैररिकुलभयदाम्। ॐ कालाभ्राभाङ्कटाक्षैररिकुलभयदाम्। मौलिबद्धेन्दुरेखाम्। मौलिबद्धेन्दुरेखां। शङ्खैचक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्राम्। शङ्खैः चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्राम्। सिंहस्कन्दादिरूढान् त्रिभुवनमखिलन्। सिंहस्कन्धाधिरूढान् त्रिभुवनमखिलन्। तेजसा पूरयन्तीम्। तेजसा पूरयन्तीन्। ध्यायेद्दुर्गां जयाख्यान् त्रिदशपरिवृतां। ध्यायेद्दुर्गां जयाख्यान् त्रिदशपरिवृतां। सेवितां सिद्धिकामैः। सेवितां सिद्धिकामैः। ध्यानम्। ॐ कालाब्राभाङ्कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खैचक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धादिरूढान् त्रिभुवनमखिलं तेजसा पूरयन्तीन् ध्यायेद्दुर्गां जयाख्यां त्रिदशपरिवृतां सेवितां सिद्धिकामैः। ध्यानम्। ॐ कालाभ्राभाङ्कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खैः चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्ते। ध्यायेद्दुर्गां जयाख्यान् त्रिदशपरिवृतां सेवितां सिद्धिकामैः। ऋषिरुवाच। ऋषिरुवाच। शक्रादयः सुरगणा निहतेति वीर्ये। शक्रादयः सुरगणा निहतेति वीर्ये। तस्मिन् दुरात्मनि सुरारिबले च देव्या। तस्मिन् दुरात्मनि सुरारिबले च देव्या। तान्तुष्टुः प्रणतिनम्रशिरोधरां सा। तान्तुष्टुवुः प्रणतिनम्रशिरोधरां सा। वाग्भिः प्रहर्षपुलकोद्गमचारुदेहाः। वाग्भिः प्रहर्षपुलकोद्गमचारुदेहाः। शक्रादयः सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तान्तुष्टुः प्रणतिनम्रशिरोधरां सा वाग्भिः प्रहर्षपुलकोद्गमचारुदेहाः। शक्रादयः सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तान्तुष्टुवुः प्रणतिनम्रशिरोधरां सा वाग्भिः प्रहर्षपुलकोद्गमचारुदेहाः। देव्या यया ततमिदं जगदात्मशक्त्या। देव्या यया ततमिदं जगदात्मशक्त्या। निःशेष देवगणशक्तिसमूहमूर्त्या। निःशेष देवगणशक्तिसमूहमूर्त्या। तामम्बिकामखिलदेवमहर्षिपूज्याम्। तामम्बिकामखिलदेवमहर्षिपूज्याम्। भक्त्या नतास्म विददातु शुभानि सा नः। भक्त्या नतास्म विदधातु शुभानि सा नः। देव्यायया ततमिदै जगदात्मशक्त्या। निःशेष देवगणशक्तिसमूहमूर्त्या। तामम्बिकामखिलदेवमहर्षिपूज्याम्। भक्त्या नतास्म विददातु शुभानि सा नः। देव्यायया ततमिदै जगदात्मशक्त्या। निःशेषदेवगणाशक्तिसमूहमूर्त्या। तामम्बिकामखिलदेवमहर्षिपूज्यां। भक्त्या नतास्म विदधातु शुभानि सा नः। यस्याः प्रभावमतुलं भगवाननन्तो। यस्याः प्रभावमतुलं भगवाननन्तो। ब्रह्मा हरश्च न हि वक्तुमलं बलं च। ब्रह्मा हरश्च न हि वक्तुमलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय। सा चण्डिकाखिलजगत्परिपालनाय। नाशाय चाशुभभयस्य मतिं करोतु। नाशाय चाशुभभयस्य मतिं करोतु। यस्याः प्रभावमतुलं भगवाननन्तो। ब्रह्मा हरश्च न हि वक्तुमलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय। नाशाय चाशुभभयस्य मतिं करोतु। यस्याः प्रभावमतुलं भगवाननन्तो। ब्रह्मा हरश्च न हि वक्तुमलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय। नाशाय चाशुभभयस्य मतिं करोतु। या श्रीस्वयं सुकृतिनां भवनेष्वलक्ष्मीः। या श्रीस्वयं सुकृतिनां भवनेष्वलक्ष्मीः। पापात्मनां कृतधियां हृदयेषु बुद्धिः। पापात्मनां कृतधियां हृदयेषु बुद्धिः। श्रद्धा सतां कुलजनप्रभवस्य लज्जा। श्रद्धा सतां कुलजनप्रभवस्य लज्जा। तां त्वान्नतास्म परिपालय देवि विश्वम्। तां त्वां नतास्म परिपालय देवि विश्वम्। या श्रीस्वयं सुकृतिनां भवनेष्वलक्ष्मीः। पापात्मनां कृतधियां हृदयेषु बुद्धिः। श्रद्धा सतां कुलजनप्रभवस्य लज्जा। तां त्वान्नतास्म परिपालय देवि विश्वम्। या श्रीस्वयं सुकृतिनां भवनेष्वलक्ष्मीः। पापात्मनां कृतधियां हृदयेषु बुद्धिः। श्रद्धा सतां कुलजनप्रभवस्य लज्जा। तां त्वां नतास्म परिपालय देवि विश्वम्। किं वर्णयाम तव रूपमचिन्त्यमेतत्। किं वर्णयाम तव रूपमचिन्त्यमेतत्। किञ्चातिवीर्यमसुरक्षयकारि भूरि। किञ्चातिवीर्यमसुरक्षयकारि भूरि। किञ्चाहवेषु चरितानि तवाति यानि। किञ्चाहवेषु चरितानि तवाति यानि। सर्वेषु देव्यसुरदेवगणादिकेषु। सर्वेषु देव्यसुरदेवगणादिकेषु। किं वर्णयाम तव रूपमचिन्त्यमेतत् किञ्चातिवीर्यमसुरक्षयकारि भूरि किञ्चाहवेषु चरितानि तवातीयानि सर्वेषु देव्यसुरदेवगणादिकेषु। किं वर्णयाम तव रूपमचिन्त्यमेतत् किञ्चातिवीर्यमसुरक्षयकारि भूरि किञ्चाहवेषु चरितानि तवातीयानि सर्वेषु देव्यसुरदेवगणादिकेषु। हेतुः समस्तजगतां त्रिगुणापि दोषैः। हेतुः समस्तजगतां त्रिगुणापि दोषैः। न ज्ञायसे हरिहरादिभिरप्यपारा। न ज्ञायसे हरिहरादिभिरप्यपारा। सर्वाश्रयाखिलमिदं जगदंशभूतम्। सर्वाश्रयाखिलमिदं जगदंशभूतम्। अव्याकृता हि परमा प्रकृतिस्त्वमाद्या। अव्याकृता हि परमा प्रकृतिस्त्वमाद्या। सर्वाश्रयाखिलमिदं जगदंशभूतमव्याकृता हि परमा प्रकृतिस्त्वमाद्या। सर्वाश्रयाखिलमिदं जगदंशभूतमव्याकृता हि परमा प्रकृतिस्त्वमाद्या। हेतुः समस्तजगतां त्रिगुणापि दोषैः। न ज्ञायसे हरिहरादिभिरप्यपारा। सर्वाश्रयाखिलमिदं जगदंशभूतमव्याकृता हि परमा प्रकृतिस्त्वमाद्या। हेतुः समस्तजगतां त्रिगुणापि दोषैः। न ज्ञायसे हरिहरादिभिरप्यपारा। सर्वाश्रयाखिलमिदं जगदंशभूतमव्याकृता हि परमा प्रकृतिस्त्वमाद्या। यस्याः समस्तसुरता समुदीरणेन। यस्याः समस्तसुरता समुदीरणेन। तृप्तिं प्रयाति सकलेषु मकेषु देवि। तृप्तिं प्रयाति सकलेषु मखेषु देवि। स्वाहासि वै पितृगणस्य च तृप्तिहेतुर्। स्वाहासि वै पितृगणस्य च तृप्तिहेतुर्। उच्चार्यसे त्वमत एव जनैः स्वदा च। उच्चार्यसे त्वमत एव जनैः स्वधा च। स्वाहासि वै पितृगणस्य च तृप्तिहेतुरुच्चार्यसे त्वमत एव जनैः स्वदा च। स्वाहासि वै पितृगणस्य च तृप्तिहेतुरुच्चार्यसे त्वमत एव जनैः स्वधा च। यस्याः समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मकेषु देवि। स्वाहासि वै पितृगणस्य च तृप्तिहेतुरुच्चार्यसे त्वमत एव जनैः स्वदा च। यस्याः समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी। स्वाहासि वै पितृगणस्य च तृप्तिहेतुरुच्चार्यसे त्वमत एव जनैः स्वधा च। या मुक्तिहेतुरविचिन्त्य महार्वतात्वं। या मुक्तिहेतुरविचिन्त्य महाव्रता त्वम्। अभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः। अभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः। मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैर्। मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैर् विद्यासि सा भगवती परमा हि देवी। विद्यासि सा भगवती परमा हि देवी। मोक्षार्तिभिर्मुनिभिरस्तसमस्तदोषैर्विद्यासि सा भगवती परमा हि देवी। मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैर्विद्यासि सा भगवती परमा हि देवी। या मुक्तिहेतुरविचिन्त्य महारता त्वम् अव्यस्यसे सुनियतेन्द्रियतत्त्वसारैः। मोक्षार्तिभिर्मुनिभिरस्तसमस्तदोषैर्विद्यासि सा भगवती परमा हि देवी। या मुक्तिहेतुरविचिन्त्य महाव्रता त्वम् अभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः। मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैर्विद्यासि सा भगवती परमा हि देवी। शब्दात्मिका सुविमलर्घ्यजुषान्निधानम्। शब्दात्मिका सुविमलर्घ्यजुषान्निधानम्। उद्गीतरम्यपदपाठवतां च साम्नाम्। उद्गीथरम्यपदपाठवतां च साम्नाम्। देवी त्रयी भगवती भवभावनाय। देवी त्रयी भगवती भवभावनाय। वार्ता च सर्वजगतां परमार्तिहन्त्री। वार्ता च सर्वजगतां परमार्तिहन्त्री। शब्दात्मिका सुविमलर्घ्यजुषान्निधानम्। उद्गीतरम्यपदपाठवतां च साम्नाम्। देवी त्रयी भगवती भवभावनाय। वार्ता च सर्वजगतां परमार्तिहन्त्री। शब्दात्मिका सुविमलर्घ्यजूषान्निधानम्। उद्गीथरम्यपदपाठवतां च साम्नां। देवी त्रयी भगवती भवभावनाय। वार्ता च सर्वजगतां परमार्तिहन्त्री। मेधासि देवि विदिता किल शास्त्रसारा। मेधासि देवि विदिताखिलशास्त्रसारा। दुर्गासि दुर्गभवसागरनौरसङ्गा। दुर्गासि दुर्गभवसागरनौरसङ्गा। श्रीकैटबारिहृदयैककृतादिवासा। श्रीकैटभारिहृदयैककृताधिवासा। गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा। गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा। मेधासि देवि विदिता किल शास्त्रसारा। दुर्गासि दुर्गभवसागरनौरसङ्गा। श्रीकैटबारिहृदयैककृताधिवासा। गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा। मेधासि देवि विदिताखिलशास्त्रसारा। दुर्गासि दुर्गभवसागरनौरसङ्गा। श्रीकैटभारिहृदयैककृताधिवासा। गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा। ईषत्सहासममलं परिपूर्णचन्द्र। ईषत्सहासममलं परिपूर्णचन्द्र। बिम्बानुकारिकनकोत्तमकान्तिकान्तम्। बिम्बानुकारिकनकोत्तमकान्तिकान्तम्। ईषत्सहालममलं परिपूर्णचन्द्रबिम्बानुकारिकनकोत्तमकान्तिकान्तम्। ईषत्सहासममलं परिपूर्णचन्द्रबिम्बानुकारिकनकोत्तमकान्तिकान्तम्। अत्यद्भुतं प्रवृतमात्तरुषा तथापि। अत्यद्भुतं प्रहृतमात्तरुषा तथापि। वक्त्रं विलोक्य सहसा महिषासुरेण। वक्त्रं विलोक्य सहसा महिषासुरेण। ईषत्सहालममलं परिपूर्णचन्द्रबिम्बानुकारिकनकोत्तमकान्तिकान्तम्। अत्यद्भुतं प्रवृतमातरुषा तथापि। वक्त्रं विलोक्य सहसा महिषासुरेण। ईषत्सहासममलं परिपूर्णचन्द्रबिम्बानुकारिकनकोत्तमकान्तिकान्तम्। अत्यद्भुतं प्रहृतमात्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण। दृष्ट्वा तु देवि कुपितं भ्रुकुटीकरालम्। दृष्ट्वा तु देवि कुपितं भ्रुकुटीकरालम्। उद्यच्च शाङ्कसदृशच्छवि यन्न सद्यः। उद्यच्छशाङ्कसदृशच्छवि यन्न सद्यः। प्राणान्मुमोच महिषस्तदतीव चित्रम्। प्राणान्मुमोच महिषस्तदतीव चित्रम्। कैर्जीव्यते हि कुपितान्तकदर्शनेन। कैर्जीव्यते हि कुपितान्तकदर्शनेन। दृष्ट्वा तु देवि कुपितं भ्रुकुटीकरालम्। उद्यच्च शाकसदृशच्छवि यन्न सद्यः। प्राणान्मुमोच महिषस्तदतीव चित्रं। कैर्जीव्यते हि कुपितान्तकदर्शनेन। दृष्ट्वा तु देवि कुपितं भ्रुकुटीकरालम्। उद्यच्छशाङ्कसदृशच्छवि यन्न सद्यः। प्राणान्मुमोच महिषस्तदतीव चित्रं। कैर्जीव्यते हि कुपितान्तकदर्शनेन। देवि प्रसीद परमा भवती भवाय। देवी प्रसीद परमा भवती भवाय। सद्यो विनाशयसि कोपवती कुलानि। सद्यो विनाशयसि कोपवती कुलानि। विज्ञातमेतदधुनैव यदस्तमेतन्। विज्ञातमेतदधुनैव यदस्तमेतन्। नीतं बलं सुविपुलं महिषासुरस्य। नीतं बलं सुविपुलं महिषासुरस्य। विज्ञातमेतदधुनैव यदस्तमेतन्नीतं बलं सुविपुलं महिषासुरस्य। विज्ञातमेतदधुनैव यदस्तमेतन्नीतं बलं सुविपुलं महिषासुरस्य। देवि प्रसीद परमा भवती भवाय। सद्यो विनाशयसि कोपवती कुलानि। विज्ञातमेतदधुनैव यदस्तमेतन्नीतं बलं सुविपुलं महिषासुरस्य। देवी प्रसीद परमा भवती भवाय। सद्यो विनाशयसि कोपवती कुलानि। विज्ञातमेतदधुनैव यदस्तमेतन्नीतं बलं सुविपुलं महिषासुरस्य। ते सम्मता जनपदेषु धनानि तेषान्। ते सम्मता जनपदेषु धनानि तेषान्। तेषां यशांसि न च सीदति धर्मवर्गः। तेषां यशांसि न च सीदति धर्मवर्गः। धन्यास्त एव निभृतात्मजभृत्यधारा। धन्यास्त एव निभृतात्मजभृत्यदारा। तेषां सदाभ्युदयदा भवती प्रसन्ना। येषां सदाभ्युदयदा भवती प्रसन्ना। ते सम्मता जनपदेषु धनानि तेषां। तेषां यशांसि न सच्चिदति धर्मवर्गः। धन्यास्त एव निभृतात्मजभृत्यदारा। येषां सदाभ्युदयदा भवती प्रसन्ना। ते सम्मता जनपदेषु धनानि तेषां तेषां यशांसि न च सीदति धर्मवर्गः। धन्यास्त एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवती प्रसन्ना। धर्म्याणि देवि सकलानि सदैव कर्माणि। धर्म्याणि देवि सकलानि सदैव कर्माणि। न्यत्यादृतः प्रतिदिनं सुकृती करोति। यत्याधृतः प्रतिदिनं सुकृती करोति। धर्म्याणि देवि सकलानि सदैव कर्माण्यत्यादृतः प्रतिदिनं सुकृती करोति। धर्म्याणि देवि सकलानि सदैव कर्माण्यत्याधृतः प्रतिदिनं सुकृती करोति। स्वर्गं प्रयाति च ततो भवती प्रसादाल्। स्वर्गं प्रयाति च ततो भवती प्रसादाल्। लोकत्रयेऽपि फलदाननुदेवितेन। लोकत्रयेऽपि फलदा ननु देवि तेन। स्वर्गं प्रयाति च ततो भवती प्रसादाल्लोकत्रयेऽपि फलदाननुदेवितेन। स्वर्गं प्रयाति च ततो भवती प्रसादाल्लोकत्रयेऽपि फलदा ननु देवि तेन। धर्म्याणि देवि सकलानि सदैव कर्माण्यद्यतादृथ प्रतिदिनं सुकृती करोति। स्वर्गं प्रयाति च ततो भवती प्रसादाल्लोकत्रयेऽपि फलदाननुदेवितेन। धर्म्याणि देवि सकलानि सदैव कर्माण्यत्याधृतः प्रतिदिनं सुकृती करोति। स्वर्गं प्रयाति च ततो भवती प्रसादाल्लोकत्रयेऽपि फलदा ननु देवि तेन। दुर्गे स्मृता हरसि भीतिमशेषजन्तोः। दुर्गे स्मृता हरसि भीतिमशेषजन्तोः। स्वस्तैः स्मृता मतिमतीव शुभान् ददासि। स्वस्थैः स्मृता मतिमतीव शुभान् ददासि। दारिद्र्यदुःखभयहारिणि का त्वदन्या। दारिद्र्यदुःखभयहारिणि का त्वदन्या। सर्वोपकारकरणाय सदार्द्रचित्ता। सर्वोपकारकरणाय सदार्द्रचित्ता। दुर्गे स्मृता हरसि भीतिमशेषजन्तोः। स्वस्तैः स्मृता मतिमतीव शुभान् ददासि। दारिद्र्यदुःखभयहारिणि का त्वदन्या। सर्वोपकारकरणाय सदार्द्रचित्ता। दुर्गे स्मृता हरसि भीतिमशेषजन्तोः। स्वस्थैः स्मृता मतिमतीव शुभान् ददासि। दारिद्र्यदुःखभयहारिणि का त्वदन्या। सर्वोपकारकरणाय सदार्द्रचित्ता। येभिर्हतैर्जगदुपैति सुखं ततैते। एभिर्हतैर्जगदुपैति सुखं तथैते। कुर्वन्तु नाम नरकाय चिराय पापम्। कुर्वन्तु नाम नरकाय चिराय पापम्। सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु। सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु। मत्वेति नूनमहितान् विनिहंसि देवि। मत्वेति नूनमहितान् विनिहंसि देवि। येभिर्हतैर्जगदुपैति सुखन्ततैते। कुर्वन्तु नाम नरकाय चिराय पापम्। सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु। मत्वेति नूनमहितान् विनिहंसि देवि। एभिर्हतैर्जगदुपैति सुखं तथैते। कुर्वन्तु नाम नरकाय चिराय पापम्। सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु। मत्वेति नूनमहितान् विनिहंसि देवि। दृष्ट्वैव किन्न भवति प्रकरोति भस्म। दृष्ट्वैव किन्न भवति प्रकरोति भस्म। सर्वासुरानरिषु यत्प्रहिणोषि शस्त्रम्। सर्वासुरानरिषु यत्प्रहिणोषि शस्त्रम्। लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता। लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता। इत्थं मतिर्भवति तेष्वपि तेति साध्वी। इत्थं मतिर्भवति तेष्वपि तेति साध्वी। दृष्ट्वैव किन्न भवति प्रकरोति भस्म। सर्वासुरानरिषु यत्प्रहणोषि शस्त्रम्। लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता। इत्थं मतिर्भवति तेष्वपि तेति साध्वी। दृष्ट्वैव किन्न भवति प्रकरोति भस्म। सर्वासुरानरिषु यत्प्रहिणोषि शस्त्रम्। लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता। इत्थं मतिर्भवति तेष्वपि तेति साध्वी। खड्गप्रभानिकरविस्फुरणैस्ततोग्रैः। खड्गप्रभानिकरविस्फुरणैस्तथोग्रैः। शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम्। शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम्। यन्नागता विलयमंशुमदिन्दुखण्ड। यन्नागता विलयमंशुमदिन्दुखण्ड। योग्याननन्तव विलोकयतां तदेतत्। योग्याननन्तव विलोकयतां तदेतत्। यन्नागता विलयमंशुमदिन्दुखण्ड। योग्याननन्तव विलोकयतां तदेतत्। यन्नागता विलयमंशुमदिन्दुखण्ड। योग्याननन्तव विलोकयतां तदेतत्। खड्गप्रभानिकरविस्फुरणैस्ततोग्रैः। शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम्। यन्नागता विलयमंशुमदिन्दुखण्ड। योग्याननं तव विलोकयतां तदेतत्। खड्गप्रभानिकरविस्फुरणैस्तथोग्रैः। शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम्। यन्नागता विलयमंशुमदिन्दुखण्ड। योग्याननन्तव विलोकयतां तदेतत्। दुर्वृत्तवृत्तशमनं तव देवि शीलम्। दुर्वृत्तवृत्तशमनं तव देवि शीलम्। रूपं तथैतदविचिन्त्यमतुल्यमन्यैः। रूपं तथैतदविचिन्त्यमतुल्यमन्यैः। वीर्यं च हन्तृ पराक्रमाणाम्। वीर्यं च हन्तृहृतदेव पराक्रमाणाम्। वैरिष्वपि प्रकटितैव दया त्वयेत्थम्। वैरिष्वपि प्रकटितैव दया त्वयेत्थम्। दुरुत्तरुत्तशमनं तव देवि शीलम्। रूपं तथैतदविचिन्त्यमतुल्यमन्यैः। वीर्यं च हन्तृरुतदेव पराक्रमाणां। वैरिष्वपि प्रकटितैव दया त्वयेत्थम्। दुर्वृत्तवृत्तशमनं तव देवि शीलम्। रूपं तथैतदविचिन्त्यमतुल्यमन्यैः। वीर्यं च हन्तृहृतदेव पराक्रमाणां। वैरीष्वपि प्रकटितैव दया त्वयेत्थम्। येनोपमा भवतु तेस्य पराक्रमस्य। केनोपमा भवतु तेस्य पराक्रमस्य। रूपं च शत्रुभयकार्यतिहारि कुत्र। रूपं च शत्रुभयकार्यतिहारि कुत्र। चित्ते कृपा समरनिष्ठुरता च दृष्टा। चित्ते कृपा समरनिष्ठुरता च दृष्टा। त्वय्येव देवि वरदे भुवनत्रयेऽपि। त्वय्येव देवि वरदे भुवनत्रयेऽपि। केनोपमा भवतु तेस्य पराक्रमस्य। रूपं च शत्रुभयकारितिहारि कुत्र। चित्ते कृपा समरनिष्ठुरता च दृष्टा। त्वय्येव देवि वरदे भुवनत्रयेऽपि। केनोपमा भवतु तेस्य पराक्रमस्य। रूपं च शत्रुभयकार्यतिहारि कुत्र। चित्ते कृपा समरनिष्ठुरता च दृष्टा। त्वय्येव देवि वरदे भुवनत्रयेऽपि। त्रैलोक्यमेतदखिलं रिपुनाशनेन। त्रैलोक्यमेतदखिलं रिपुनाशनेन। त्रातं त्वया समरमूर्धनि तेऽपि हत्वा। त्रातं त्वया समरमूर्धनि तेऽपि हत्वा। नीता दिवं रिपुगणा भयमप्यपास्तम्। नीता दिवं रिपुगणा भयमप्यपास्तम्। अस्माकमुन्मदसुरारिभवन्नमस्ते। अस्माकमुन्मदसुरारिभवन्नमस्ते। त्रैलोक्यमेतदखिलं रिपुनाशनेन। त्रातं त्वया समरमूर्धनि तेऽपि हत्वा। नीता दिवं रिपुगणा भवमप्यपास्तम्। अस्माकमुन्मदसुरारिभवन्नमस्ते। त्रैलोक्यमेतदखिलं रिपुनाशनेन। त्रातं त्वया समरमूर्धनि तेऽपि हत्वा। नीता दिवं रिपुगणा भयमप्यपास्तम्। अस्माकमुन्मदसुरारिभवन्नमस्ते। शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके। शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके। घण्टास्वनेन नः पाहि चापज्यान्निस्वनेन च। घण्टास्वनेन नः पाहि चापज्यानिस्वनेन च। शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके। घण्टास्वनेन नः पाहि चापज्यान्निस्वनेन च। शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके। घण्टास्वनेन नः पाहि चापज्यानिस्वनेन च। प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे। प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे। ब्राह्मणेनात्मशूलस्य उत्तरस्यान्ततेश्वरि। ब्राह्मणेनात्मशूलस्य उत्तरस्यान्तथेश्वरि। प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे। ब्राह्मणेनात्मशूलस्य उत्तरस्यान्तथेश्वरि। प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे। ब्राह्मणेनात्मशूलस्य उत्तरस्यान्तथेश्वरि। सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते। सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते। यानि चात्यर्थघोराणि तैरक्षास्मास्तथा भुवम्। यानि चात्यर्थघोराणि तैरक्षास्मांस्तथा भुवम्। सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते। यानि चात्यर्थघोराणि त्रैरक्षास्मांस्तथा भुवम्। सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते। यानि चात्यर्थघोराणि तैरक्षास्मांस्तथा भुवम्। खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके। खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके। करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः। करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः। खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके। करपल्लवसङ्गीनि त्रैरस्मान् रक्ष सर्वतः। खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके। करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः। ऋषिरुवाच। ऋषिरुवाच। एवं स्तुता सुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः। एवं स्तुता सुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः। अर्चिता जगतां दात्री तथा गन्धानुलेपनैः। अर्चिता जगतां धात्री तथा गन्धानुलेपनैः। एवं स्तुता सुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः। अर्चिता जगतां धात्री तथा गन्धानुलेपनैः। एवं स्तुता सुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः। अर्चिता जगतां धात्री तथा गन्धानुलेपनैः। भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैः सुधूपिता। भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैः सुधूपिता। प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान्। प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान्। भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैः सुधूपिता। प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान्। भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैः सुधूपिता। प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान्। देव्युवाच। देव्युवाच। व्रियतां त्रिदशाः सर्वे यदस्मत्थोऽभिवाञ्छितम्। व्रियतां त्रिदशाः सर्वे यदस्मत्तोऽभिवाञ्छितम्। ददाम्यहमतिप्रीत्या स्तवैरेभिः सुपूजिता। दधाम्यहमतिप्रीत्या स्तवैरेभिः सुपूजिता। व्रियतां त्रिदशाः सर्वे यदस्मत्तोऽभिवाञ्छितम्। ददाम्यहमतिप्रीत्या स्तवैरेभिः सुपूजिता। व्रियतां त्रिदशाः सर्वे यदस्मत्तोऽभिवाञ्छितम्। ददाम्यहमतिप्रीत्या स्तवैरेभिः सुपूजिता। देवावूचुः। देवा ऊचुः। भगवत्या कृतं सर्व न किञ्चिदवशिष्यते। भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते। यदयन्निहतः शत्रुरस्माकं महिषासुरः। यदयन्निहतः शत्रुरस्माकं महिषासुरः। भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते। यदयन्निहतः शत्रुरस्माकं महिषासुरः। भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते। यदयन्निहतः शत्रुरस्माकं महिषासुरः। यदि चापि वरो देयस्त्वयास्माकं महेश्वरि। यदि चापि वरो देयस्त्वयास्माकं महेश्वरि। संस्मृता संस्मृता त्वन्नो हिंसेतः परमापदः। संस्मृता संस्मृता त्वन्नो हिंसेथाः परमापदः। यदि चापि वरो देयस्त्वयास्माकं महेश्वरि। संस्मृता संस्मृता त्वन्नो हिंसेताः परमापदः। यदि चापि वरो देयस्त्वयास्माकं महेश्वरि। संस्मृता संस्मृता त्वन्नो हिंसेथाः परमापदः। यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने। यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने। तस्य वित्तर्धिर्विभवैर्धनदारादिसम्पदाम्। तस्य वित्तद्धिर्विभवैर्धनदारादिसम्पदाम्। यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने। तस्य वित्तर्धिर्विभवैर्धनदारादिसम्पदाम्। यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने। तस्य वित्तद्धिर्विभवैर्धनदारादिसम्पदाम्। वृद्धये स्मत्प्रसन्ना त्वं भवेताः सर्वदाम्बिके। वृद्धयेऽस्मत्प्रसन्ना त्वं भवेथाः सर्वदाम्बिके। ऋषिरुवाच। ऋषिरुवाच। इति प्रसादिता देवैर्जगतोऽर्थे ततात्मनः। इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः। ततेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप। तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप। इति प्रसादिता देवैर्जगतोऽर्थे ततात्मनः। तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप। इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः। तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप। इत्येतत्कथितं भूप सम्भूता सा यथा पुरा। इत्येतत्कथितं भूप सम्भूता सा यथा पुरा। देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी। देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी। इत्येतत्कथितं भूप सम्भूता सा यथा पुरा। देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी। इत्येतत्कथितं भूप सम्भूता सा यथा पुरा। देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी। पुनश्च गौरी देहा सा समुद्भूता यथाभवत्। पुनश्च गौरी देहात् सा समुद्भूता यथाभवत्। वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः। वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः। पुनश्च गौरी देहा सा समुद्भूता यथाभवत्। वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः। पुनश्च गौरी देहा सा समुद्भूता यथाभवत्। वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः। रक्षणाय च लोकानां देवानामुपकारिणी। रक्षणाय च लोकानां देवानामुपकारिणी। तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते। तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते। रक्षणाय च लोकानां देवानामुपकारिणी। तच्छृणुष्व महाख्यातै यथावत् कथयामि ते। रक्षणाय च लोकानां देवानामुपकारिणी। तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते। इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे श्रीदेवी माहात्म्ये इन्द्रादिस्तुतिर्नाम चतुर्थोऽध्यायः। इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे श्रीदेवी माहात्म्ये इन्द्रादिस्तुतिर्नाम चतुर्थोऽध्यायः।